ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। अद्य अस्माभिः कृत्प्रत्ययाः विचार्यन्ते। इयं संज्ञा केन सूत्रेण विधीयते इति ज्ञायते किम्? कृत् संज्ञा विधायकं सूत्रम् कृदतिङ् इति। तत्र तृतीयाध्यायस्य प्रथमपादे थ्री टू 92 सूत्रं धातोः इति तृतीयाध्यायस्य अन्तिमसूत्रं यावत् अधिक्रियते। सर्वत्रापि धातोः धातोः इति गच्छति अनुवृत्तिः। अयमेव धात्वधिकारः इति कथ्यते। अस्मिन् धात्वधिकारे एव सूत्रं वर्तते 93। किमस्ति? कृदतिङ् इति। तन्नाम धात्वधिकारे, अस्मिन् धात्वधिकारे अन्ये धात्वधिकाराः वर्तन्ते। यथा पूर्वमपि, एतस्मात् पूर्वमपि धात्वधिकाराः वर्तन्ते। ते धात्वधिकाराः न स्वीकार्यः, अयमेव धात्वधिकारः स्वीकार्यः। अस्मिन् धात्वधिकारे ये प्रत्ययाः विहिताः वर्तन्ते तेषु प्रत्ययेषु तिङ् भिन्नाः प्रत्ययाः, अतिङ् इत्यस्ति। अतिङ् नाम तिङ् भिन्नाः इत्यर्थः। ये तिङ् भिन्नाः प्रत्ययाः वर्तन्ते ते सर्वेपि प्रत्ययाः कृत्संज्ञकाः भवेयुरिति। इदमेव कृत्संज्ञाविधायकं सूत्रम्। अस्मिन् धात्वधिकारे विहितेषु प्रत्ययेषु मध्ये तिङ् प्रत्यय भिन्नाः प्रत्ययाः कृत्संज्ञकाः भवन्ति इत्यर्थः। ये प्रत्ययाः विहिताः वर्तन्ते तत्र तव्यत् अस्ति, तव्य, अनीयर् अस्ति, शतृ, शानच्, त, तवतु, घञ्, तुमुन्, त्वा, एते सर्वेपि प्रत्ययाः अस्मिन्नेव अधिकारे पठिताः वर्तन्ते, विहिताः वर्तन्ते। तस्मात् ते सर्वेपि कृत्संज्ञकाः एव भवेयुः। नाम प्रत्ययानाम् अर्थः कः इति आलोचनीयो वर्तते। तस्मादपि पूर्वम् एते कृत्संज्ञकाः कस्मात् विहिताः वर्तन्ते? कस्मात्? प्रकृतेः। कस्याः प्रकृतेः? धातोः। धातोः एव धातोः कृत्प्रत्ययाः विहिताः। केचन प्रत्ययाः प्रातिपदिकात् विहिताः वर्तन्ते, केचन प्रत्ययाः पदात् विहिताः वर्तन्ते, तद्धितप्रत्ययाः। एवं अन्येषां प्रत्ययानां विधिः अन्यादृशः वर्तते। एते कृत्प्रत्ययाः धातोः एव विहिताः, न तु प्रातिपदिकात्
न तु पदात्। धातुः कृत् एतत् सर्वम् एतद्वयं मिलित्वा किं भवति? कृदन्तं भवति। कृदन्तः कृदन्तः शब्दः भवति। कृदन्तस्य का संज्ञा भवेत्? यदि अयं कृदन्तः तदा अस्य का संज्ञा भवेत्? कृत्तद्धित समासाश्च इति प्रातिपदिक संज्ञा भवेत्। कृदन्तं प्रातिपदिकं भवति। प्रातिपदिकात् किं भवेत्? न, प्रातिपदिकात् किञ्चित् कश्चित् प्रत्ययः भवेत्। सुप् प्रत्ययः अत्र भवेत्। तस्मादेतत् सर्वं मिलित्वा किं भवेत्? सुबन्तं पदम्। धातुः कृत् सुप्, एतत् सर्वं मिलित्वा सुबन्तं पदं भवेत्। आदौ कृत् प्रत्ययः पश्चात् सुप् प्रत्ययो भवेत्, तदैव सुबन्तं पदम् इत्युच्यते। अत्र कृत् प्रत्ययानाम् अर्थाः के के भवेयुरित्यस्माभिरालोचनीयम्। तस्मात् पूर्वं कञ्चन प्रश्नं पृच्छामि। कति कारकाणि वर्तन्ते? सप्त। षट् कारकाणि वर्तन्ते। के कानि कारकाणि वर्तन्ते? कर्ता, कर्म, करणं, संप्रदानम्, अपादानम्, षष्ठं कारकम् अधिकरणम्। एतानि षट् कारकानि भवन्ति। कारकं नाम किम्? क्रियान्वयिकारकम् इति कथ्यते। क्रियान्वयिकारकम् यस्य क्रियया सह साक्षात् सम्बन्धो वर्तते, यं विना क्रिया एव न सिद्ध्यति, तदेव कारकम् इत्युच्यते। कारकं विना क्रिया न सिद्ध्यति। अहं वदामि चेत् मां विना वदनक्रिया न सम्भवेत्। तस्माद् अहं वदनक्रियायाः कर्ता, कारकं भवामि। एतानि षट् कारकाणि भवन्ति। एते कारकम् इत्यपि संज्ञा एव। एतानि सर्वाण्यपि संज्ञाः एव। कर्ता, कर्म इत्यादयः। तदपि अष्टाध्याय्यां विहितं वर्तते। एताः संज्ञाः अपि अष्टाध्याय्यां विहिता वर्तन्ते। तद् अस्माभिः यदा वयं कारकप्रकरणस्य विचारं कुर्मः तदा अस्माभिर्दृश्यते। अधुना एतावत् पर्याप्तं। षट् कारकाणि वर्तन्ते। एते सर्वेपि अत्र क्रिया वर्तते। क्रियान्वयिनः यथा कश्चन सूर्यः वर्तते, सूर्यं परितः सर्वे ग्रहाः भवन्ति। कर्ता, कर्म, करणम् इत्यादयः इत्यादीनि षट् कारकाणि यथा ग्रहाः, भूमिः,
शुक्रग्रहः, मंगलः, बुधः, एते सर्वेपि यथा सूर्यं परितः भ्रमन्ति, सूर्यः एव तेषां केन्द्रं वर्तते, तथैव एते सर्वेपि एतानि सर्वाण्यपि कारकाणि क्रियायाः परितः वर्तन्ते। सर्वे धातवः, धातोः अर्थः कः? कश्चिदपि धातुर्वर्तते, तस्य अर्थः कः? धातुर्नाम पदं वर्तते, शब्दः। यदि भूधातुः इति कथ्यते अथवा दा धातुः इति कथ्यते, गम धातुः इति कथ्यते, एतत् किं? धातुर्नाम शब्दरूपमेव, वर्णात्मकः शब्दः। किन्तु अस्य अर्थः कः? धातोः अर्थः सर्वदा क्रिया भवेत्। प्रायः सर्वदा धातोः अर्थः क्रिया एव भवेत्। धातोः अर्थः क्रिया भवति। गम धातुर्नाम गमिक्रिया, तस्य अर्थः गमिक्रिया, गमनक्रिया एव तस्य अर्थः। तस्मात् व्याकरणस्य केन्द्रे क्रिया एव वर्तते। सर्वे शब्दाः धातोः एव उत्पद्यन्ते, धातोः अर्थः क्रिया। यदा वयं कञ्चित् कृत् प्रत्ययम् अत्र योजयामः, तदा किं भवति? एतेषां कारकाणाम् अर्थः भवति तत्र। कृत् प्रत्ययः प्रायः एतेषु षट्सु कारकेषु किंचित् कारकं भवेत्। कृत् प्रत्ययस्य अर्थः एतेषु षट्सु कारकेषु एकं कारकं भवेत्। गम इति गम दा धातुरस्माभिः स्वीक्रियते। दा इति क्रिया, दानक्रिया। तस्य कर्ता वर्तते, दानक्रियायाः कर्ता। कर्तृर्थे मया तृच् प्रत्ययः योज्यते। कर्ता इत्यर्थः, दानक्रिया तस्य कर्ता, दानक्रियाकर्ता इति तस्य अर्थः भवेत्। दातृ, दानक्रियायाः अर्थः कर्ता, दाता इति भवेत् प्रथमा विभक्तौ। एवं षट्सु कारकेषु, कारकस्य कारकार्थेषु कृत् प्रत्ययाः भवन्ति। अपरम् एकं वर्तते, अपरः एकः अर्थः वर्तते भावः इति। भावः नाम किम्? भावः इति क्रियापर्यायः। भावः नाम क्रिया। भावः इत्युच्यते वा क्रिया इत्युच्यते वा एका एव। कदाचित् कृत् प्रत्ययः भावार्थकः अपि भवति। भावः नाम क्रिया। यथा गम धातुः अन ल्युट् प्रत्ययः अन इत्यस्ति, किं भवेत्? गमनम्। गम इति धातुः गमनम्, अन इत्यस्य अर्थः भावः, क्रिया। गमनं नाम गमनक्रिया इत्येव अर्थः। एवं कृत् प्रत्ययः
षट्सु कारकेषु तस्य अर्थाः षट्सु कारकेषु एकं कारकं स्यात् अथवा भावः स्यात्। एवं सप्त एव अर्थाः सप्त अर्थाः सप्तसु कश्चन अर्थः भवेदेव कृत्प्रत्ययस्य। अस्माभिः त्रिषु स्तरेषु कृत्प्रत्ययस्य अर्थः अवगन्तव्यः। त्रिषु स्तरेषु प्रथमस्तरः द फर्स्ट लेवल कृत्प्रत्ययस्य अर्थः कारकाणि अथवा भावः। एतत् कृत्प्रत्ययानां प्रथमस्तरे अयम् अर्थः। एतेषु सप्तसु अर्थेषु कश्चन अर्थः कृत्प्रत्ययस्य भवेदेव। सो अस्माभिर्विचार्यं कः प्रत्ययः कस्मिन् अर्थे वर्तते, कर्तरि वा कर्मणि वा करणे वा संप्रदाने वा अपादाने वा अधिकरणे वा भावे वा इति विचार्यम्। अयं प्रथमः स्तरः। इतः परं द्वितीयः स्तरः अस्ति। द्वितीये स्तरे त्रयः कालाः वर्तन्ते। भूत वर्तमान भविष्यत्। एते त्रयः कालाः वर्तन्ते। कश्चन कृत्प्रत्ययः भूते भवेत्, कश्चन वर्तमाने भवेत्, कश्चन भविष्यति भवेत्। अन्येषां कृत्प्रत्ययानां कालः न भवेत्। नो कालः न भवेदेव। विशिष्य तस्य कालः न भवेत्। एते चत्वारः भवेयुः। भूतः वर्तमानं भविष्यत् कालः नास्ति। एतेषु सप्तसु एकः भवेदेव, किन्तु एतेषु त्रिषु भवेद्वा न वा एवमपि कदाचित् भवेत् कदाचित् न भवेत्। केषाञ्चित् कृत्प्रत्ययानां कालः विहितः, यथा तप्रत्ययस्य कालः वर्तते भूते एव भवेत्, तव तु प्रत्ययस्यापि भूते इत्येव विहितं वर्तते। किन्तु केषाञ्चित् कृत्प्रत्ययानां यथा तृच्च इत्यस्ति एतेषां कालः नास्ति। अयं द्वितीयः स्तरः, सेकेंड लेवल। अधुना तृतीयः स्तरः। तृतीये स्तरे अन्यः कश्चिदर्थः अपि भवेत्। In addition to these two, something more will be there. For example, kritya pratyaya have the meaning of arha, yogya, etc. So, first we should see whether it is used, it is in 6 karakas or bhava. That is first consideration. Second consideration, which time. And third consideration, is there any additional meaning in addition to these? So thus there are 3 levels. गतः सर्वेपि कृत्प्रत्ययाः कर्तरि एव भवेयुः. This is utsarga. Utsarga means general rule. By default, all कृत्प्रत्ययास are कर्तरि. कर्तरि कृत् इत्येव सूत्रं वर्तते. उत्सर्गतः सर्वेपि प्रत्ययाः कर्तरि स्युः. किन्तु तस्य अपवादाः वर्तन्ते. केचन प्रत्ययाः कर्मणि भावे स्युः, यथा
So there are all the other things are exceptions. If it is mentioned, you should understand it is in that sense. If it is not mentioned, you should take kartari. So let's consider the first form of krit. They are called kritya pratyayas. कृत्सु एव केचन विशिष्टाः कृत् प्रत्ययाः वर्तन्ते, तेषां संज्ञा वर्तते कृत्य इति. कृत् एतेषु कृत्सु एव केचन विशिष्टाः कृत् प्रत्ययाः वर्तन्ते, तेषां संज्ञा कृत्य इति. कृत्याः कृत्य प्रत्यया कृत्य. कृत्य प्रत्ययाः के इति चेत् तव्यत्, अनियर्, अनियर्, यत्, न्यत्, एतादृशाः प्रत्ययाः वर्तन्ते. एते कृत्य प्रत्ययाः इति कथ्यन्ते. एते कृत्य प्रत्ययाः, एतेषाम् अर्थः कः इत्यस्माभिः त्रिषु स्तरेषु विचारणीयम्. प्रथमतः षट्सु कारकेषु भाव क्रियायाम् एतेषाम् अर्थः कः इति चेत् एते कर्मणि भावे च विहिताः वर्तन्ते. सर्वेपि कृत्प्रत्ययाः कर्मणि वा भावे वा विहिताः वर्तन्ते. भावकर्मणोः इति. भाव अथवा कर्म, भावकर्मणोः विहिताः वर्तन्ते. कालः वर्तते वा तेषाम् इति चेत् कालः नास्ति. कालः न तत्र न विहितः. कश्चित् अन्यः अर्थः वर्तते वा इति चेत् अस्ति. कदाचित् कृत्यप्रत्ययाः अर्ह अर्थे विहिताः वर्तन्ते. अर्हे कृत्यतृचश्च इत्यस्ति, योग्यार्थे अर्हार्थे. कदाचित् विध्यर्थे, विध्यर्थे विहिताः वर्तन्ते. कदाचित् शक्यार्थे विहिताः वर्तन्ते. एते अर्थाः कृत्यप्रत्ययानां वर्तन्ते. यथा कार्यम् इत्यस्ति. न्यत्, न्यत् इति कृत्यप्रत्ययः. कृ इति कृधातुः, कृधातोः न्यत् इति कृत्यप्रत्ययः. कार्यम् अथवा तव्यत्, तव्य, कर्तव्यम् इति भवेत्. कर्तव्य, कर्तव्य इत्यस्य कः अर्थः? कर्तुं योग्यं, कर्तुम् अर्हम्. अथवा विधिः स्यात्, त्वया इदं कर्तव्यम् इत्युच्यते चेत् करणीयम् इति विधिः स्यात्. अथवा शक्यार्थः, कर्तव्यं नाम कर्तुं शक्यम् इत्यपि भवेत् कदाचित्. अयं भावकर्मणोः इति विहितः वर्तते. तस्मात् यदि सः धातुः तस्य कर्म नास्ति, यदि अस्य धातोः कर्म नास्ति चेत् अयं भावे भवेत्. यदि कर्म अस्ति तर्हि प्रत्ययः कर्मणि स्यात्. सो एते कृत्प्रत्ययानां संक्षिप्तः परिचयः अयम्. अधुना केचन अन्ये कृत्प्रत्ययाः
अस्माभिर्दृश्यन्ते। प्रमुखाः केचन कृत्प्रत्ययाः, प्रसिद्धाः केचन कृत्प्रत्ययाः वर्तन्ते। शत्रुशानच्च इत्यस्ति। शत्रुशानच्च एतयोः अर्थे भेदः नास्ति। एकस्मिन्नेव अर्थे उभावपि प्रत्ययौ विहितौ वर्तेते। किन्तु कदा शत्रुप्रत्ययः भवेत्, कदा शानच्च प्रत्ययः भवेदिति व्यवस्था वर्तते। शानच्च प्रत्ययः कदा भवेत्? शानच्चिति आत्मनेपदम्, अस्य आत्मनेपदसंज्ञा वर्तते। अस्य आत्मनेपदसंज्ञा वर्तते। यथा तिङ् प्रत्ययेषु त आतां झ इत्येतेषाम् आत्मनेपदसंज्ञा वर्तते, तथा अस्यापि आत्मनेपदसंज्ञा वर्तते। तस्मात् यदा आत्मनेपदप्रत्ययः भवेत् तदा एव एतेषां प्रयोगः भवेत्। अन्यथा तस्मिन्नर्थे शत्रुप्रत्ययः एव भवेत्। यदि आत्मनेपदस्य निमित्तं किञ्चित् वर्तते तदा शानच्च प्रत्ययस्य प्रयोगो भवेत्। यदा आत्मनेपदस्य निमित्तं नास्ति तदा शत्रुप्रत्ययः भवेत्। अधुना शत्रुप्रत्ययस्य शानच् प्रत्ययस्य प्रयोगः कथं भवति इति किञ्चित् विचार्यते मया। आधिक्येन न विचार्यते, किञ्चिदेव विचार्यते। आङ्ग्लभाषायां केचन जनाः वदन्ति पार्टिसिपल् इति। पार्टिसिपल् इत्यस्ति। पार्टिसिपल् नाम किम्? वाट् इस् पार्टिसिपल्? यदा कश्चन वर्ब् अस्ति, आङ्ग्लभाषया एव वदामि, पार्टिसिपल् इति तु आङ्ग्लविचारः न तु पाणिनीयविचारः। पाणिनीयशब्दशास्त्रे पार्टिसिपल् इति संज्ञा एव नास्ति। पार्टिसिपल् समानकः कश्चित् विचारः अत्र नास्ति एव। तत् समाना काचित् संज्ञा नास्ति व्याकरणे। एतत्तु ये आङ्ग्लदृष्ट्या संस्कृतं पठन्ति ते अमुं शब्दं प्रयुञ्जते। प्रायः यथा अहम् अवगच्छामि, पार्टिसिपल् नाम यदा कश्चन शब्दः क्रियापदः भवेत् किन्तु एकस्मिन् वाक्ये मुख्यक्रिया न भवेत्, गौणीक्रिया भवेत्, तदा पार्टिसिपल् इति कथ्यते। एते शत्रुशानच्च एतावपि प्रायः तथैव भवन्ति। एकस्मिन् वाक्ये एते क्रियात्वेनैव प्रायः प्रयुज्यन्ते, किन्तु मुख्यक्रियारूपेण न प्रयुज्यन्ते। अधुना दृश्यते अस्माभिः शत्रुशानच्च, तत्र सूत्रद्वयं वर्तते। शत्रुशानच्च विधायकौ, विधायके द्वे सूत्रे स्तः। लटः शत्रुशानचा वप्रथमा समानाधिकरणे इति। अस्य संख्या का लटः शत्रुशानचा वप्रथमा समानाधिकरणे इति।
लटः शतृशानचौ अप्रथमासमानाधिकरणे एतयोः शतृशानचोः वैशिष्ट्यं किमिति चेत् एते लकारस्य स्थाने आदिश्यन्ते। एतौ शतृशानचौ लकारस्य स्थाने आदेशाः भवन्ति। अन्ये कृत्प्रत्ययाः साक्षादेव आयान्ति धातोः, किन्तु एतौ शतृशानचौ धातोः साक्षान्न आयान्ति। They don't come directly. First there is a lat. Suppose kr plus lat. Then in the place of lat you get shatra or shanach. Latah sthane etau adesho bhavatah. That is the speciality of shatra and shanach. Therefore, they are also like ting pratyayas. Shatra and shanach are also ladeshaha. Lakarasya sthane adeshaha bhavanti. Kada latah sthane etayoho adeshaha bhaveditya vichari. सर्वदा आदेशः न भवेत्, विकल्पेनाप्यादेशो न भवेत्। अयम् आदेशः वैकल्पिकोऽपि नास्ति। कदाचित् आदेशः भवेत्। कदा इति इदं सूत्रं वदति। लटः शतृशानचौ अप्रथमासमानाधिकरणे इति। सो रामः गच्छति इत्यस्ति। अत्र सामानाधिकरण्यं वर्तते। अस्मिन् वाक्ये कस्य केन सामानाधिकरण्यं वर्तते? रामः फलं खादति इत्यस्ति। रामः फलं खादति। अस्मिन् वाक्ये कस्य केन सह सामानाधिकरण्यं वर्तते? रामः सामानाधिकरण्यं नाम किम्? No. See, this is Rama. Okay. When two words or two affixes in a sentence refer to the same, they are called samanadhikaranya. They are called samanadhikarana. Here adhikarana means artha. This is adhikarana. Adhikarana means artha. Ramaha. Who is Rama? This is Rama. Khadati. No. We have added this ti pratyaya. In what sense? Ekavachana purprathama. No. Ti we have added in what sense we have added? Kartari or karmani? Kartari. This is kartari. The ti pratyaya is kartari. Therefore, who is the karta? So ti is also referring to Rama. Ti pratyayasya artha api karta Ramaha. Ramaha ityasya shabdasyapi artha Ramaha eva. Therefore, these two have same adhikarana. Therefore, they are called samanadhikarana. Asya anena samanadhikaranyam vartate. Asya anena samanadhikaranyam vartate. Idam anena samanadhikaranam. Idam anena samanadhikaranam. और अस्य अनेन सामानाधिकरण्यं वर्तते.
अस्य अनेन समानाधिकरण्यं वर्तते. I hope you understand this. So now see this is Ti and Rama. Ti is Lat. Ti is Ladesha. It has come in the place of Lat Lakara. So Lat is in this Lat or Ti is in Samanadhikarana with Rama. What is the vibhakti of Rama? Prathama vibhakti. Therefore it is Prathama Samanadhikarana. Prathamaya saha Ti ityasya samanadhikaranyam vartate. Therefore it is in samanadhikarana with Prathama vibhakti. Therefore it has Prathama samanadhikaranya. Ramaha phalam khadati ityartha. But the sutra says aprathama samanadhikarane. When there is samanadhikar, when it is samanadhikarana, but it is aprathama, not with the prathama vibhakti, then lat will get shatru or shanach. So let me explain this a little more. It's a little complicated. You will have to work on it a bit more. Don't expect me to make everything understood at a stretch, because so many things are involved. You should have a paradigm of this working of Sanskrit. So, yeah. When this aprathama samanadhikarana happens, let me show you. When do we see? Before this, we should also remember when we put prathama vibhakti. Kartari is not prathama. When do we put prathama vibhakti? See, that's why for understanding Kridanta we should discuss vibhakti also. When do we put to represent the karta the meaning directly. Karma. All those things are Karma. no, prathama vibhakti I am asking. Not necessarily doer, it can be object also. Ramena phalam khadyate. It can be karma also. How can you say karta? Yeah, there is a vyavastha. No. See, there are two things, abhihita and anabhihita. Abhihita and anabhihita. What is abhihita? Abhihita means if something is referred to by the thing, by the verb, by the main verb of a sentence, then it is called abhihita. I am simplifying the definition of abhihita. See, like gacchati, we have Rama and Grama. This Ti is in karta, kartari. Therefore, Ti is referring to something, denoting something. Abhidadhati. The Ti is abhidadhati, means it is referring to something. What? Rama, karta. And who is the karta? This person, this word Rama. So Rama becomes abhihita by Ti. No, Panini doesn't say abhihita will get prathama. He doesn't say. If the karta is anabhihita, anabhihite kartari, what?
Anabhihite kartari tritiya vibhakti should come for anabhihita karta. Anabhihita karta should get tritiya vibhakti. And anabhihita karma should get dvitiya vibhakti. Therefore, this is anabhihita karma because grama is not referred to by ti. Therefore, it will become dvitiya vibhakti. Gramam. Rama is karta, but it is not anabhihita. Therefore, it cannot take tritiya vibhakti. Then, whatever is anabhihita, whatever is abhihita, he does not really say this, but we have to understand. Abhihita is prathama. Anything which is abhihita will become prathama. Abhihite prathama. So Rama is abhihita. Therefore, it will become prathama vibhakti. Not because he is karta. He is abhihita, therefore prathama. Yeah. So abhihite prathama. That is why there is prathama samanadhikaranya. Ramaha gramam gacchati. Suppose I make it anabhihita, the ti is not referring to this, then it will become tritiya. Yeah. Yeah. Ramena gramaha gamyate. So now let me give an example. Ramaha hasati devadattaha Ramam pashyati. Devadattaha Ramam pashyati. Ramaha hasati Devadattaha Ramam pashyati. Two different sentences. Now, I want to combine the information in these two sentences into one sentence. Then what I should do? See, hasati is there. See, here Rama and hasati are in samanadhikarana. Therefore, hasati is in prathama samanadhikarana. Hasati is lat. Ti is lat. Lat is in prathama samanadhikarana. Therefore, there is a lat. Now in this sentence, Rama is dvitiya vibhakti. Okay. Yeah, anabhihita karma. In this Rama is karma. In this Rama is karta. So now I want to bring hasati here to support Rama, to qualify Rama. So devadattaha hasati Ramam pashyati. Now hasati should be fit here, but Ramam is in dvitiya vibhakti and hasati is in samanadhikarana with Rama because it is kartari and Rama is the karta of hasati. But Ramam is in dvitiya because it is the object of pashyati. Therefore, it is in aprathama samanadhikarana. Now the aprathama samanadhikarana has come. Therefore, Panini says, in the place of hasati, the lataha shatrashana chau. Yeah. Hasantam Ramam pashyati. See, this is the concept.
If you don't know this, you won't know why it is so. So that is Lata Shatrashana Chau Aprathama Samanadhikarani. See, in effect, what happens? This Shatranta has become a adjective, a Visheshana for Rama. So, Latashyatrashana cha Vaprathama Samanadhikarani effectively converts a lat ending, a lat tinganta into an adjective, into a Visheshana. Devadattaha hasantam ramam pashyati. So, like that, any other vibhakti, not prathama vibhakti. In prathama vibhakti, you don't, it won't become visheshana like that. Generally, it won't become. There are a few exceptions. If you make this into prathama vibhakti, then it should be hasat. Yeah. Ramaha hasati. It will come back to that. So that is one usage of Shatrashanach. This is only one sutra. There are other sutras also. There is another sutra talking about Shatrashanach. What? Lakshana hetvoh kriyayaha. Yeah, 3 to 126. So, yeah. Shatra Shanach are used when a kriya is a lakshana of another kriya. One action qualifies another action. For example, Ramaha hasati. Ramaha gayati. Hasati and gayati. I want to qualify gayati with hasati. How? Ramaha hasan gayati. Hasan gayati. Ramaha hasan gayati. Smiling or laughing, he sings. Hasan Ramaha Gayati. So Yeah. Hasan Visheshna Padam of Rama. Is it not a Visheshna? No, it is qualifying gayati. It is qualifying gayati. Hasan gayati. Yeah. Then one kriya is a hetu for another kriya. Then also it is possible. Like Ramaha Ramaha karma karoti. Ramaha jivati. Ramaha karma kurvanna jivati. So karma, doing karma is a hetu for jivati. Usage of Shatrashanach.
So these are in the place of lat. Then we have other past participle, what is called past participle by some people. Ta and tavatu. Ta and tavatu. These are collectively called nishtha. Tak tavatu nishtha. They are in the past tense. Bhute. Shatra and Shanacha are Vartamane. Because they have come in the place of lat. That's why they are Vartamane. They are not directly mentioned as Vartamane. In effect, they are Vartamane. So these are Bhute. Bhute, Nishtha. The Nishtha Pratyaya is in Bhute. Tak tavatu Nishtha, Bhute Nishtha. So among them, Tavatu is Kartari. Idli Dvayam Khaditavan. It is Kartari. Ramaha Idli Dvayam Khaditavan. Kartari. And Tavatu, Ta Pratyaya is unique. Most often it is Karmani. Generally it is Karmani. But in some contexts, it can be Kartari also. Yeah. For some dhatus, it can be both Karmani and Kartari. For example, Gatyartha dhatu. Gatyartha dhatus. Ta can be both Karmani and Kartari. For example, Ramaha Gramam Gatavan. Ramaha Gramam Gataha. Both are correct. Because ta can be Kartari. So seeing the context, you have to know whether it is used in Kartari or Karmani. Likewise, Akarmaka dhatus. Any Akarmaka dhatus. Ta can be both Kartari and Karmani. Gatyartha karmaka shlesha shing sthasa vasajana ruha jiryati bhyascha. There is a sutra. So, Adi karmani taha kartaricha gatyartha karmaka shlesha shing stha asa vasajana ruha jiryati bhya. So it makes the possible in Kartari also to some dhatus. So this is about past participle. Ta and tavatu. Yeah. So I think, yeah. And then there are some avyaya kritaha. Some krit pratyayas are avyaya. Generally, krit pratyas are not avyaya. Some krit pratyas are avyaya. What are avyaya krit? Tva. Lyap. Lyap is not an independent affix. It's not an independent pratyaya. It is a substitution in the place of tva only. So, samase ananya purve tva lyap. Yeah. Tumun, tva and tumun, these are very main two avyaya kritaha. So, tva pratyaya, you know very well, samana kartrikayoho purvakale. Tva pratyaya is used when two actions are done by the same person, samana karta. Then the action which is done before another action,
it is put in twa. For example, Ramaha khadati Ramaha griham gacchati Ramaha vidyalayam gacchati. Yeah. Two actions are there. So now I want to say this action as something preceding this action in a same sentence. Ramaha khaditva or bhojanam kritva bhuktva vidyalayam gacchati khaditva vidyalayam gacchati. So samana kartrikayo, both actions are done by the same person. Purvakale, the first action will be in twa. Then, so tumun is kriyartha kriya. There is something called kriyartha kriya. Tumun and love, kriyayam kriyarthayam. An action is done for another action. Then the action which is done for another action, not that, for which action the other action is done, that will be in tumun. Yeah. So Ramaha bhoktum bhoktum mahanasam gacchati. Bhoktum mahanasam gacchati. Gacchati is kriyartha kriya. When there is a kriyartha kriya, then the other kriya which is meant for which this kriya is meant, it is in tumun. It is upapada. If kriyartha kriya is upapada, upapada means another related word, then tumun is used. Yeah. तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तुकामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्.